ॐ देवी चन्द्रघण्टायै नमः। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धा मात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धा मात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डज प्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डज प्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं। बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकम्। विना न्यासं विना विनियोगं विना शापोद्धा विना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विवाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं। विना न्यासं विना विनियोगं विना शापोद्धा विना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विवाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने। श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने। श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विवाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने। श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विवाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं। सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं। बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। पिण्डजप्रवरारूढा चण्डकोपास्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदना विबाधाराकान्त कपोलां तुगं कुचां कमनीयां लावण्यां क्षीरकटिनितम्बनीं। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं। बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं। स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिष्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचितम्। इति श्रीदेवी चन्द्रघण्टा स्तोत्रम् एवं कवचं सम्पूर्णम्।